याय सोमाय मंगलाय बुधाय च गुरुशुक्रशनभ्य च राहवे केतवे नमः नवग्रहदेवताय नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि मंत्रहीनं क्रियाहीनं भक्तिहीनं नवग्रहदेवता यत्पूजितमया देव परिपूर्णं तरस्ते अनया ध्यान आवाहनादि षोडशोपचार पूज्य च भगवान् सर्वात्मकः ये तत्फलं सर्वं श्री यन्द्रादि अष्टदिक्पालकदेवता सहित नवग्रहदेवता अर्पणमस्तु नवग्रहदेवता संपूर्ण अनुग्रहता प्रसाद सिद्धिरस्तु तदंगत्वेन श्री महाकाली महालक्ष्मी महासरस्वती स्वरूप त्रिशक्ति स्वरूप देवतानां महालक्ष्मी देवता संपूर्ण कृपा कटाक्षरा सिद्ध्यर्थेन श्री व्यापार लक्ष्मी देवता अनुग्रहता सिद्ध्यर्थं महालक्ष्मी देवता पूजा करिष्ये हिरण्यवर्णां हरिणीं सवर्णरजतसृजां चन्द्रां हिरण्मयीं लक्ष्मीं जात वेदो ममावह महालक्ष्मी देवतायै नमः ध्यायामि ध्यानं समर्पयामि ताम आवह जात वेदो लक्ष्मीमर्पगामिनी यस्यां हिरण्यम् इन्द्रियं कामः सम्पुरुषाणः महालक्ष्मी देवतायै नमः आवाहनार्थं पुष्पं समर्पयामि अश्वपूर्वमद्यां अस्तिनाद प्रबोधने श्रियं देवी मोहपये श्रीर्मा देवी चुषितां कांसो अस्मितां हिरण्यप्राकारां रुद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं महालक्ष्मी देवतायै नमः हस्तयोः अर्घ्यं समर्पयामि मुखे आचमन्यं समर्पयामि शुद्धोदकस्थानं समर्पयामि आपोहिष्टामयोपवस्थान ऊर्जेतराधन महिरनदक्यरेजोऽवस्य वनमूर्धस्य माजेतेहनः उषतेरवमातिस्परङ्गमां वै शिक्षया जनपदापोजनयदाचनः शुद्धोदकस्थानं समर्पयामि क्षुत्तिपासामलाञ्ज्येष्ठां अलक्ष्मीर्नाशयाम्यः अबोधरसमुद्यं च सर्वान् निर्मे गृहात् वस्त्रार्धं पुष्पं समर्पयामि यज्ञोपवेतं परमं पवित्रं प्रजापतिर्यत्सहजं परस्तात् आयुष्यमग्रियं प्रथमं च शुभ्रं यज्ञोपवेतं बलमस्य तेजः यज्ञोपवेदार्थं पुष्पं ఇక్కడ కూడా పెట్టచ్చు యజ్ఞోపవేదార్థం పుష్పం సమర్పయామి గంధద్వారాంతరాదర్శాం నిత్యపుష్టాంకరేషణే ఈశ్వరేగం సర్వభూతానాం తామిహోపహవే శ్రియం దివ్యశ్రీ చందనపుష్పం సమర్పయామి आजनेते पराजने धूर्वारोहंत पुष्पने अर्धाचमणरेकानि समुद्रस्य गृहाय मे अलंकरणार्थं पुष्पपत्रये पूजयामि हरिद्रकुंकुमा समर्पयामि పూలు అందిస్తుండే వారికి అక్కడ చేయొచ్చు ఇక్కడ చేయొచ్చు ఇక్కడ మూడు చోట్ల చేయొచ్చు ఓం హైం హ్రీం శ్రీం ఓం ప్రకృత్యై నమః ఓం వికృత్యై నమః ఓం విద్యాయై నమః సర్వభూతహితప్రదాయ నమః ఓం శ్రద్ధాయ నమః విభూత్యై నమః శురభ్యై నమః పరమాత్మకాయ నమః వాత్యై నమః పద్మాలయాయ నమః పద్మాయై నమః శుచయై నమః స్వాహాయ నమః స్వరాజై నమః సురాజ నమః ధన్యాయ నమః హిరణ్మయై నమః లక్ష్మీయై నమః నిత్యపుష్టాయ నమః విభావర్త్యై నమః లక్ష్మీ ఆలెక్సస్ ట్యాగులు ఎన్ని ఉంటాయి జగనన్న దగ్గర చెప్పు చెప్పు జగనన్న కొన్ని ట్యాగులు అర్జెంట్ కావాలి జగనన్నకి ట్యాగులు ఇవ్వండి कामाक्षय नमः क्रोरसमुद्भवाय नमः अनुग्रहपतये नमः बुद्धये नमः अनघाय नमः हरिवल्लभाय नमः अशोकाय नमः अमृताय नमः देवताय नमः लोकशोकविनाशिन्याय नमः धर्मदलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षय नमः पद्मसुन्दरये नमः पद्माद्भवाय नमः पद्ममुख्ये नमः पद्मनाभप्रियाय नमः रमाय नमः अर्थं काले अकल पद्मनाभप्रियाय नमः रमाय नमः पद्ममालाधराय नमः देव्यै नमः पद्मन्यै नमः पद्मगन्धिन्यै नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रसादामुखाय नमः प्रभाय नमः चन्द्रवदनाय नमः चन्द्राय नमः चन्द्रसहोदर्याय नमः चतुर्भुजाय नमः चन्द्ररूपाय नमः इन्दिराय नमः इन्दुशेतलाय नमः आह्लादजनन्यै नमः प्रीतिपुष्करण्यै नमः शान्तये नमः शुक्लमालयाम्बराय नमः श्रीये नमः भास्कर्त्यै नमः बिलविन्दलजाय नमः वरारोहाय नमः यशस्विन्याय नमः वसुंधराय नमः उदारांगे नमः हरण्ये नमः हेममालिन्ये नमः धनदान्यकर्तिशब्दये नमः त्रैणसौम्ये नमः शुभप्रदाय नमः नृपमेशगदानन्दाय नमः वरलक्ष्मी नमः वसुप्रदाय नमः शुभाय नमः हिरण्यप्राकाराय नमः समुद्रतनयाय नमः जयाय नमः मंगलादेव्यै नमः विष्णुवक्षस्थलसिताय नमः विष्णुवत्यै नमः प्रसन्नाक्षाय नमः नारायणसमाश्रिताय नमः दारिद्र्यदंसन्यै नमः देव्यै नमः सर्वापदनिवारिण्यै नमः नवदुर्गाय नमः महाकाल्यै नमः ब्रह्मविष्णुशिवात्मकाय नमः त्रिकालज्ञानसम्पन्नै नमः भुवनेश्वर्याय नमः श्रीमहालक्ष्मीदेवताय नमः नानाविध अलङ्कारान् समर्पयामि परिमलपत्रपुष्पाणि पूजां समर्पयामि बलाय नमः धूपमाग्रापयामि ओं वनस्पतिर्भवेद्विनानागन्धेशतञ्जितः आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां बलाय नमः धूपमाग्रापयामि
वनस्पतिर्भवैर्व्येर्नानागन्धैः अग्रे यः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां बलाय नमः धूपमाग्रापयामि साध्यं द्रव्यक्तिं व्यक्तं वह्निनाजोजितं प्रियं गृहानमङ्गलं देवं त्रैलोक्यनिवरापः भर्त्यादेवं रेत्यां देवाय परमात्मने त्रहिमान्धर्काद्घोरा दिव्यज्योतिर्नमोऽस्तुते स्थापितदीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमन्यं समर्पयामि नैवेद्यं ॐ भूर्भुवस्सवः फलाय नमः धूपमाग्रापयामि स्थापितदीपं दर्शयामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तुते नैवेद्यं ॐ भूर्भुवस्सवः नैवेद्यं ॐ भूर्भुवस्सवः ॐ रचुद्रवरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यं दत्तेन वर्षिञ्जामि अमृतमस्तमृतोपस्तरणमसे श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूप त्रिशक्तिस्वरूप देवतानां महालक्ष्मी देवता स्वरूप श्री व्यापारलक्ष्मी देवता नमः।